ஸ்ரீ குருப்யோ நமः. சர்வம் நீ காண்போர் அனைவருக்கும் வணக்கம். காரிய சித்தி ஸ்ரீ ஹனுமான் மந்திரம் வால்மீகி ராமாயணத்தில் சுந்தர காண்டத்தில் உள்ளது. இது ஸ்ரீ ஹனுமானுக்கு உரிய மிகவும் விசேஷமான மந்திரமாகும். இதை பாராயணம் செய்வதால் முயற்சிகளில் வெற்றி கிடைக்கும், தடைகள் விலகும், நினைத்த காரியங்கள் அனைத்தும் நிறைவேறும். இந்த மந்திரத்தை 11, 32, 54, 108 என்ற எண்ணிக்கைகளில் சொல்லலாம். இந்த மந்திரத்தை ஸ்ரீ ஹனுமத் ஜெயந்தி அன்றும் மற்றும் மூல நட்சத்திர நாட்களிலும் பாராயணம் செய்வது விசேஷம். இயன்றவர்கள் தினமுமே இதை பாராயணம் செய்யலாம். காரிய சித்தி ஸ்ரீ ஹனுமான் மந்திரம் त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। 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 त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव।
त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव।
त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव।
त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव।
त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमः हनुमान् यत्नमास्थाय दुःखक्षयकरो भव।